तर्कसिद्धाः ये प्रमाणविशेषाः तेषां स्वतः प्रामाण्यम् उक्तं पूर्वं स्वत एव प्रामाण्यम् इति पूर्वम् उक्तमस्ति। कुत्र उक्तमस्ति? औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः तत्प्रमाणं बादरायणस्य अनपेक्षत्वादिति तत्र स्वतः प्रामाण्यम् उक्तं। शास्त्रम् अपि प्रमाणेषु अन्तर्गतं तदपि स्वतः प्रमाणं। तत्र शास्त्रमपि स्वतः प्रमाणं। स्वतः प्रमाणम् इति ज्ञातं। चोदना लक्षणार्थो धर्मः इति ततः पूर्वं सूत्रं। तेन सूत्रेण किम् उक्तं? चोदना प्रमाणमेव, चोदनैव प्रमाणम् इति उभयमपि उक्तं। तत्र किं लब्धं? तत्र वेदस्य प्रामाण्यं तावत् प्रतिज्ञातं। धर्मे वेदः प्रमाणम् इति वेदस्य प्रामाण्यं प्रतिज्ञातं। प्रतिज्ञातं वेदप्रामाण्यं प्रतिज्ञातं। प्रतिज्ञातं वेदप्रामाण्यम् इदानीं साधितम् औत्पत्तिकसूत्रेण। सर्वेषां स्वतः प्रामाण्यम् उक्तं चेत् इदानीं शास्त्रस्यापि प्रामाण्यं स्वतः लब्धम्। अनेन चोदनालक्षणार्थो धर्मः इति सूत्रं साधितं वर्तते। इदानीम् अनिमित्तं विद्यमानोपलम्भनत्वात् इति वाक्यं विचार्यते। अनिमित्तं विद्यमानोपलम्भत्वादित्यनेन चित्रादिचोदनानाम् ऐहिकफलानां तत्र प्रत्यक्षं तावत् धर्मे अप्रमाणं भविष्यति। धर्मे प्रत्यक्षं न प्रमाणं। कुतः? प्रत्यक्षं विद्यमानोपलम्भनं, विद्यमानमेव प्रत्यक्षं गृह्णाति। भविष्यति धर्मे प्रत्यक्षस्य प्रामाण्यं नास्ति इत्युक्तम्। अनेन वाक्येन किं लब्धम् इति चेत् चित्रादिचोदनानाम् ऐहिकफलानां प्रत्यक्षादिभिः असम्भवेन। पश्यतु, प्रत्यक्षं तावत् विद्यमानोपलम्भनम् इत्युक्तं। चित्रया एजेत पशुकामः इति वाक्यम् अस्ति। इदं तु ऐहिकफलं बोधयति। पशुः ऐहिकफलं पश्वादिकं बोधयति चित्रादिवाक्यं। तत्र वाक्यस्य प्रत्यक्षादिभिः असंवादः वर्तते, विसंवादः वर्तते। तत्र असंवादः किम् उक्तं? प्रत्यक्षं तावत् विद्यमानोपलम्भनम् इत्युक्तं। प्रत्यक्षेण तावत् चित्रायागकरणानन्तरं पशुफलं न दृश्यते। चित्रायागः क्रियते, पशुः झटिति भवति वा? न भवति। विसंवादः अपि वर्तते। तत्र विसंवादो नाम विरोधः, प्रत्यक्षविरोधः वर्तते। प्रत्यक्षविरोधः कुत्र वर्तते इति चेत् यदा पशवः उपलभ्यन्ते तदानीं चित्रेष्टिः नास्ति। चित्रेष्टिः क्रियते, तदनन्तरं पशुर्नोपलभ्यते। यदा पशुः उपलभ्यते तदानीं चित्रेष्टिः नास्ति। अतः विसंवादः, विरोधः, प्रत्यक्षविरोधः। अयं कार्यकारणभावः यः शास्त्रेण कथितः तस्य प्रत्यक्षसंवादः नास्ति, प्रत्यक्षविसंवादः अस्ति। संवादो नास्ति न प्रत्यक्षानुकूल्यं नास्ति, प्रत्युत प्रत्यक्षविरोधः वर्तते। स एष यज्ञायुधी यजमानः स्वर्गं लोकम् अंजसा याति इति एकं वाक्यमस्ति। तत्र यजमानः यज्ञायुधानि स्वीकृत्य स्वर्गलोकं प्रति गच्छति। तथा नास्ति किल? यज्ञायुधानि नाम स्फ्यश्च कपालानि च इति 10 यज्ञायुधानि उक्तानि। स्फ्यश्च कपालानि च अग्निहोत्र हवणी च शूर्पञ्च कृष्णाजिनञ्च शम्याचो लोखलञ्च स्फ्यश्च कपालानि च अग्निहोत्र हवणी च शूर्पञ्च कृष्णाजिनञ्च शम्याचो लोखलञ्च मुसलञ्च दृशच्च उपलाच एतानि वै इति 10 यज्ञायुधानि उक्तानि। तानि 10 यज्ञायुधानि अयं स्वीकृत्य गच्छति इत्युक्तौ प्रत्यक्षविरोधः वर्तते। अस्तु, इदानीं प्रकृतमनुसरामः। विसंवादेन च प्रामाण्यम् आक्षिप्यते। पूर्वं भाष्यकारेण उक्तं, ननु
अतथाभूतमप्यर्थं ब्रूयाच्चोदन यथा यत्किंचन लौकिकं वाक्यं नद्यास्तीरे पंचफलानि सन्ति इति तत् तथ्यमपि भवति वितथापि भवति इति पूर्वोक्तस्तु ननु अतथाभूतम् अपि अर्थं ब्रूयाच्चोदन इति पूर्वमुक्तम् अयम् आक्षेपः परलोकफल स्वर्गकामादि चोदना विषय इति विषयभेदात् अपौरुक्त्यम् अत्र पूर्वमेव भाष्यकारेण किम् उक्तं चोदना तावत् अतथाभूतमपि अर्थं वदति नद्यास्तीरे पंचफलानि सन्ति इति लौकिकवाक्यं वर्तते नद्याः तीरे पंचफलानि सन्ति इति लौकिकवाक्यं वर्तते तत् कदाचित् तथ्यं भवति कदाचित् वितथं भवति तद्वत् चोदनापि अतथाभूतम् अर्थं ब्रूयात् इति पूर्वम् उक्तं पुनः किमर्थं स एव प्रश्नः क्रियते चित्रादि चोदना अतथाभूतम् अर्थं ब्रूते इति किमर्थम् उच्यते इति चेत् पूर्वं तु किमुक्तं परलोकफल स्वर्गादि चोदना स्वर्गकामादि चोदना विषये तथा उक्तं तत्र किं समाधानम् उक्तं तत्र बाधकप्रत्ययः नास्ति करणदोषः नास्ति चोदनासु करणदोषः नास्ति यतः अपौरुषेयत्वात् वेदवाक्येषु दोषः नास्ति लौकिकवाक्येषु वक्तृदोषः वर्तते तत्र तु तादृशदोषः नास्ति स्वर्गकामो यजेत इति वाक्यं श्रूयते चेत् किं ज्ञायते यागः स्वर्गसाधनम् इति ज्ञायते यागः स्वर्गसाधनम् इति ज्ञायते तदनन्तरं यागः स्वर्गसाधनं न इति केनापि उच्यते वा यागः स्वर्गसाधनं न इति केनापि प्रमाणेन अवगम्यते वा नावगम्यते अतः कारणदोषः नास्ति बाधकप्रत्ययः नास्ति अतः स्वर्गकामो यजेते इति वाक्यविषये प्रश्नः यः कृतः सः समाहितः चित्रादि विषये कः प्रश्नः क्रियते प्रत्यक्षविरोधः पृच्छ्यते न हि प्रत्यक्षेण चित्रायागकरणानन्तरं पशुः दृश्यते ननु अतथाभूतमप्यर्थं ब्रूयात् चोदनेति चोदना मात्र परिग्रहात् अविशेषेणैव असौ आक्षेपः तत्र प्रश्नः क्रियते ननु अतथाभूतमप्यर्थं ब्रूयात् चोदना इति वाक्यमस्ति किल चोदना इत्येव तत्र उच्यते तत्र परलोकफल स्वर्गकाम चोदना इति तत्र न नोक्तम् अतथाभूतमपि अर्थं ब्रूयात् चोदना इत्येव किल तत्र उक्तमस्ति परलोक स्वर्गकाम चोदना इति तत्र उक्तं वा नास्ति भवता कथम् एवम् उच्यते चोदना मात्र परिग्रहात् अविशेषेणैव असौ आक्षेपः तथा इहापि यदा तावद् असौ विद्यमान आसीत् तदा फलं न दत्तवती यदा फलम् उत्पद्यते तदा असौ नास्ति कथम् असति फलं दास्यति इत्याक्षेपस्य स्वर्गकामचोदना समतुल्यत्वात् अविशेषत्वं तथैव अत्रापि पूर्वोक्तवाक्यं यदस्ति तत् स्वर्गकाम चोदना विषयकम् इति भवता उक्तं परन्तु तत्र चोदना इति शब्दः एव वर्तते स्वर्गकाम चोदना इति नास्ति परलोक स्वर्गकाम परलोकफल स्वर्गकाम चोदना इति नास्ति अत्रापि ऐहिकफल चित्रादि विषयक प्रश्नः इत्यपि नास्ति अत्र पंक्तिः कथम् अस्ति यदा तावद् असौ विद्यमाना आसीत् इष्टिः यदा वर्तते तदा फलं न ददाति यदा फलम् उत्पद्यते तदा असौ नास्ति यदा फलं तावत् उत्पद्यते तदा इष्टिः नास्ति कथम् असति फलं दास्यति कथम् असति फलं दास्यति इति प्रश्नः चित्रायाग विषये चित्रेष्टि विषये प्रश्नः कृतः अयं प्रश्नः ज्योतिष्टोमयागेऽपि सम्भवति यदा ज्योतिष्टोमयागः आसीत् तदानीं फलं न ददाति यदा फलं जायते स्वर्गः तदानीं ज्योतिष्टोमः नास्ति
चित्रायाग विषये कृतः प्रश्नः ज्योतिष्टोमेपि योजयितुं शक्यते। अतः विषयभेदः नास्ति। पौनरुक्त्यं भवत्येव इति प्रश्नः। पूर्ववाक्यमपि उभयत्र सम्भवति, इदं वाक्यमपि उभयत्र सम्भवति इति चेत् उच्यते पूर्वाक्षेपस्तावत् परलोकफलविषये एव। पूर्वाक्षेपः परलोकफलविषयकः एव भवति। तत्र हि प्रमाणान्तराक्षेपः शब्दः, प्रमाणान्तरापेक्षः शब्दः न स्वातन्त्र्येण प्रमाणम्। शब्दस्तावत् प्रमाणान्तरम् अपेक्षते, व्युत्पत्तिः अपेक्षिता। शब्देन अर्थज्ञानं भवति चेत् व्युत्पत्तिः अपेक्षिता। व्युत्पत्तिः अपेक्षिता। व्युत्पत्तिः नास्ति चेत् शब्दः अर्थं न बोधयति। सत्यं वा? व्युत्पत्तिस्तु कथं भवति? व्युत्पत्तिर्नाम शक्तिग्रहः। शक्तिग्रहः कथं भवति? प्रत्यक्षादिना भवति। प्रमाणान्तरापेक्ष शब्दः, प्रमाणान्तरापेक्षः शब्दः न स्वातन्त्र्येण प्रमाणं, स्वातन्त्र्येण प्रमाणं न भवति। न च चोदनार्थे प्रमाणान्तरमस्ति, अतः अप्रमाणं चोदने इत्ययम् आक्षेपः। चोदनार्थे प्रमाणान्तरं किमपि नास्ति, अतः चोदना अप्रमाणम् इति आक्षेपः कृतः। अवगतं वा? चोदनार्थे प्रमाणान्तरम् अस्ति, अतः अप्रमाणं चोदना इति आक्षेपः तत्र कृतः। स चायं परलोकफलविषये एव सम्भवति, परलोकफलविषयकः एव भवति। पशुकामचोदनासु हि यदि तावत् कर्मानन्तरमेव पश्वादीनि उपलभ्यन्ते, ततः अपेक्षित मूलप्रमाणलाभात् सिद्ध्यति चोदनायाः प्रामाण्यम्। अपेक्षित मूलप्रमाणं नाम प्रत्यक्षम्। अपेक्षित मूलप्रमाणं लब्धं। पशुयागः कृतः, झटिति पशुः दृष्टः, तर्हि प्रत्यक्षेणैव साध्यसाधनभावम् अयम् अवगच्छति। प्रत्यक्षेणैव साध्यसाधनभावम् अयम् अवगच्छति। अपेक्षित मूलप्रमाणलाभात् सिद्ध्यति चोदनायाः प्रामाण्यम्। अथ नोपलभ्यन्ते तर्हि प्रमाणान्तरेण बाधः भवति इति कृत्वा अप्रामाण्यं वक्तुं शक्यते। तत्र अतः आक्षेप सारूप्य प्रतिपादन व्यसनं मास्तु इति पुनः वदामि। तत्र आक्षेप वैलक्षण्यं वर्तते। तत्र पुनः अहं वदामि, पूर्वं यः प्रश्नः भाष्ये कृतः परलोकफल स्वर्गादि विषये प्रश्नः कृतः। तत्र किम् उक्तम् अस्ति इत्युक्तौ शब्दः ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यादि शब्दः स्वातन्त्र्येण प्रमाणं नास्ति। मया स्वातन्त्र्येण इत्यस्य कः अर्थः उक्तः? व्युत्पत्ति सापेक्षः शब्दः प्रमाणम् इति अर्थः उक्तः। एवमपि वक्तुं शक्यते। परलोक विषयक वाक्यानि स्वर्गफल साधन बोधक वाक्यानि अर्थापत्य अपूर्वं सिद्धं चेदेव प्रमाणानि भवन्ति, प्रमाणान्तर सापेक्षाणि। प्राभाकरमते अपूर्वं विध्यर्थः भवतु, एतेषां मते नास्ति। अर्थापत्य अपूर्वं सिद्ध्यति चेदेव एतानि वाक्यानि प्रमाणानि भवन्ति। परन्तु अपूर्व विषये, अपूर्वम् अस्ति इति विषये किमपि प्रमाणं नास्ति, किमपि प्रमाणं नास्ति। अस्ति इति सिद्धान्तः भवतु, किमपि प्रमाणं नास्ति, अतः चोदना अप्रमाणम् इति आक्षेपः। अयम् आक्षेपः परलोकफलविषयकः एव भवति। अयम् आक्षेपः परलोकफलविषयकः एव भवति। अवगम्यते वा? अपूर्वं प्रमाणान्तरेण सिद्धं चेदेव अयं साध्यसाधनभावः सेत्स्यति इति। पशुकामचोदना विषये तु तथा नास्ति। अपूर्वस्य प्रसक्तिरेव नास्ति। पशुः ऐक्यफलम्। अत्र चित्रायागः क्रियते, पशुः लब्धश्चेत् प्रमाणं, शास्त्रं प्रमाणं, न लभ्यते चेत् शास्त्रम् अप्रमाणम्। अत्र अपूर्वस्य प्रसक्तिरेव नास्ति। अतः अयम् अन्यः आक्षेपः इति। तस्मात् सतावत् परलोकफलविषयः, अयं तु ऐहिकफलविषयः। अयं नाम आक्षेपः। न हि पारलौकिकस्य फलस्य अनन्तरकाल अनुपलब्ध्या निरासः सम्भवति।
तदेव वदति ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यस्ति। स्वर्गः मया इदानीं यागः क्रियते अनन्तरक्षणे स्वर्गः भवति इति विचिन्त्य कोऽपि न करोति। स्वर्गः अनन्तरं स्वर्गस्तु बहुकालानन्तरमेव भवति इति अयं जानाति। स्वर्गः बहुकालानन्तरमेव भवति इति अयं जानाति। ज्ञात्वैव अयं यागानुष्ठानं करोति। यागानुष्ठानं करोति तर्हि यागः कृतः स्वर्गो न लब्धः अतः निरासः भवितुमर्हति वा? न हि तेन अनन्तरं भवितव्यं जन्मान्तरभावित्वात्। तेन स्वर्गेण अनन्तरं भवितव्यम् इति न निर्बन्धः नास्ति। जन्मान्तरभावित्वात् स्वर्गस्तु जन्मान्तरे भवति। ननु असती कथं फलं दास्यति इति तुल्यं नेति ब्रूमः अपूर्वद्वारेण संभवात्। तत्र उच्यते असती कथं फलं दास्यति। इष्टिः फलकाले नास्ति, चित्रेष्टिः क्रियते अनन्तरं पशुफलं लभ्यते। तस्मिन् समये चित्रेष्टिः नास्ति किल, तर्हि ज्योतिष्टोमतुल्यत्वमस्ति इति चेत् न तुल्यं। नेति ब्रूमः अपूर्वद्वारेण संभवात्। अपूर्वद्वारा तत्र फलं दास्यति, अपूर्वद्वारा फलं दास्यति इति ब्रूमः। स्वर्गो हि स्वभावात् देहान्तर अनुभवनीयत्वात् तदनन्तर असंभावित्वेन शास्त्रार्थ अवधारण वेलायामेव निश्चीयते इति अपूर्वम् अन्तर्भाव्यैव तत्र शास्त्रार्थः अवधार्यते। पश्यतु, स्वर्गः स्वभावात् देहान्तर अनुभवनीयः। अनन्तरं ज्योतिष्टोम अनन्तरं वा दर्शपूर्णमास अनन्तरम् असंभावितः स्वर्गः। अयं विषयः शास्त्रार्थ अवधारण वेलायामेव अवगतः। शास्त्रार्थः यदा अवगम्यते तदानीम् अपूर्वमन्तर्भाव्यैव अवगम्यते। तच्च चिरस्थायी, तच्च अपूर्वं चिरकालं तिष्ठति। इष्टिर्वा ज्योतिष्टोमो वा चिरकालं न तिष्ठति, तज्जन्यम् अपूर्वं चिरकालं तिष्ठति इति कारणस्य अविनाशात् कारणस्य विनाशः नास्ति इति कृत्वा संभवति कालान्तरे स्वर्गस्य उत्पत्तिः। कालान्तरे स्वर्गस्य उत्पत्तिः भवितुमर्हति। पश्वादयस्तु अनन्तरमपि सम्भवन्ति, पश्वादयस्तु अनन्तरमपि भवितुमर्हन्ति। अतः अनन्तरं कुतः पश्वादयः न जायन्ते इति प्रश्नः क्रियते। एवञ्च चित्रादीनां शास्त्रार्थ अवधारण, चित्रादीनां इष्टीनां चोद्यमानानां चित्रादीनां शास्त्रार्थ अवधारण समये अपूर्व प्रणाडी नावगम्यते। अपूर्व प्रणाडी अपूर्व द्वारकत्वं नावगम्यते। चित्रया यजेत पशुकामः इत्युक्तं। चित्रायागः क्रियते चेत् पशुः भवति, वेदपारायणं क्रियते चेत् झटिति संभावना दीयते इतिवत् पारायणं समाप्यते संभावना दीयते। तद्वत् अनेन चिन्तितं चित्रायागः क्रियते पशुः भविष्यति इति। स्वरूपेणैव फलसाधनत्वं शास्त्रार्थः अवधार्यते। स्वरूपेणैव फलसाधनत्वं चित्रादीनां शास्त्रार्थः अयमेव साध्य साधनभावः शास्त्रस्य अर्थः अवधार्यते। तथा च अनन्तरमेव फलेन भवितव्यं। फलं तावत् अनन्तरमेव भवेत्। कालान्तरे कर्मस्वरूपस्य विनष्टत्वात् कारणत्वं नास्ति। अनन्तरञ्च फलम् अनुपलब्ध्यैव निरस्तं। न पशुयागः कृतः अनन्तरमेव पशुः जातः इति वक्तुं न शक्यते। योग्यानुपलब्ध्या पश्वभावः भवति, पश्वभावः सिद्धः। एवं किल, तत्र पशुस्तु कालान्तरे भवति, तदानीम् इदं कर्म विनष्टं। पशुः इदानीमेव भवति इति शपथः कर्तुं न शक्यते। पशुः इदानीमेव जातः इति वक्तुं न शक्यते। कुतः? कस्यापि नोपलभ्यते किल। अतः चित्रादिचोदनानाम् अप्रामाण्यम् इति पूर्वपक्षः। न च अनुष्ठानानन्तरं फलानुपलब्ध्यैव शास्त्रार्थे अपूर्वम् अन्तर्भावयितुं शक्यते। तत्र वदति अनुष्ठान अनन्तरं फलं नोपलब्धम्, अतः अपूर्वम् अन्तर्भावयतु। ज्योतिष्टोमः अपूर्वद्वारा स्वर्गसाधनं, ज्योतिष्टोमः अपूर्वद्वारा स्वर्गसाधनम् इति भवता शास्त्रार्थ अवधारण वेलायामेव अवगम्यते।
शास्त्रार्थावधारणवेलायामेव ज्योतिष्टोमः अपूर्वद्वारा स्वर्गसाधनम् इति अवगम्यते किल। तद्वत् चित्रायागस्थलेपि अवधार्यताम्। चित्रायागः कृतः झटिति फलं न जातम्, अतः चित्रायागः अपूर्वद्वारा फलसाधनम् इति शास्त्रार्थः अवगम्यताम्। शास्त्रार्थ अवधारणवेलायामेव अपूर्वम् अन्तर्भावयतु इति प्रश्नः। तथा न कर्तुं शक्यते। शास्त्रार्थ अवधारणपूर्वकम् अनुष्ठानं कर्तव्यम्। अनुष्ठानपूर्वकं शास्त्रं न भवति। शास्त्रार्थं ज्ञात्वा अनुष्ठानं कर्तव्यम्। अनुष्ठानं कृत्वा अस्य शास्त्रस्य अयमेव अर्थः इति तु अवधारयितुं न शक्यते। तस्मात् ऐहिकानाम् अत्र आक्षेपः इति युक्तो विषयभेदः। सारम् इदमस्ति। किं सारं? पूर्वं तावत् ज्योतिष्टोमादि यागाः अपूर्वद्वारा फलसाधनानि भवन्ति इति वाक्यश्रवणेनैव ज्ञातं। वाक्यश्रवणेनैव ज्ञातं। ज्ञानानन्तरं किं जातम्? एवं ज्ञानानन्तरं किं जातं? तत्र नद्यास्तीरे पञ्चफलानि सन्ति इति लौकिकवाक्यं कदाचित् तथ्यं भवति, कदाचित् वितथं भवति। तथा भवितुमर्हति वा? कालान्तरे स्वर्गः भविता इत्यत्र किं प्रमाणं? को निश्चयः इति प्रश्नः तत्र कृतः। अत्र तु तथा न कृतः। पश्वादिफलम् ऐहिकफलम् अस्ति, चित्रायागः कृतः। अत्र शास्त्रार्थ अवधारणवेलायाम् अपूर्वं नान्तर्भावितं। विषयभेदाच्च न्यायो भिद्यते। न्यायो नाम तत्र नीतिः इत्युच्यते किल। विषयभेदाच्च न्यायो भिद्यते। न्यायः नाम तत्र तत्र कश्चन निर्णयः क्रियते किल। अयमेव न्यायः इति अस्मिन् शास्त्रे उच्यते। अयं न्यायः पूर्वपक्षन्यायः सिद्धान्तन्यायः इति उच्यते। परलोकफलासु प्रमाणापेक्षितत्वम् आक्षेपन्यायः। परलोकफलासु क्रियासु परलोकफलासु क्रियासु प्रमाणापेक्षितत्वं। तत्र प्रमाणम् अपेक्ष्यते तत्र इति आक्षेपन्यायः। अवगतं वा? परलोकफलासु प्रमाणापेक्षित्वम् इति स्यात्। प्रमाणापेक्षितत्वम् इति पाठः अयुक्तः। अत्र तु प्रमाणान्तर विरोध इति न्यायभेदः। परलोकफल कर्मसु प्रमाणापेक्षा वर्तते। प्रमाणापेक्षा नाम प्रमाणापेक्षा नाम भवति इदं स्वर्गकामवाक्यं सत्यं वा वितथं वा। इदं स्वर्गकामवाक्यं सत्यं वा वितथं वा इति प्रश्नः। इदं स्वर्गकामवाक्यं सत्यं वा वितथं वा इति प्रश्नः। तथा प्रश्नः यदा भवति तदानीं किं कर्तव्यं? पूर्वपक्षी मन्यते, पश्यतु अयं साध्यसाधनभावः यः उक्तः तत् प्रमाणम् अपेक्ष्य समर्थनीयः। प्रमाणापेक्षितत्वम् अथवा प्रमाणापेक्षत्वं नाम प्रमाणम् अपेक्षितम् अस्ति। समाधानं किं? स्वतः प्रामाण्यम् इति समाधानं। ज्योतिष्टोमेन यजेत स्वर्गकामः इति वाक्यम् अपूर्वद्वारा स्वर्गं प्रति ज्योतिष्टोमयागः कारणमिति बोधयति। ज्योतिष्टोमयागः अपूर्वद्वारा स्वर्गं प्रति कारणम् इति बोधयति। अवगम्यते वा? इति बोधयति। तदानीं प्रश्नः भवति, इदं शास्त्रं बोधयति, तस्य तत्र संवादभूतं प्रमाणं किम् अस्ति? अत्र प्रमाणान्तरापेक्षा वर्तते। प्रमाणान्तर अपेक्षा इदं सत्यम् इत्यत्र किं प्रमाणं? समाधानं किम् इति चेत् समाधानं स्वतः प्रामाण्यं भवति शास्त्राणाम्, अतः प्रमाणमेव। अत्र तु किं भवति? प्रमाणान्तर विरोधः आक्षेपन्यायः। प्रमाणान्तरं प्रत्यक्ष विरोधः भवति। चित्रादि विषये प्रत्यक्ष विरोधः अस्ति। अत्र तु प्रमाणान्तर विरोध इति न्यायभेदात् अपौनरुक्त्यम्। अथवा पूर्वोक्तं स्वमते सूत्राणि व्याचक्षाणः सूत्रितमेव आक्षेपं दर्शितवान्।
इदानीं तु वृत्तिकारमतेन सूत्रेणैव आक्षेपः क्रियते इति एवम् उच्यते। पूर्वोक्तं स्वमते सूत्राणि व्याचक्षाणः, स्वमते बादरायण मते जैमिनि मते सूत्राणि व्याचक्षाणः सूत्रितमेव आक्षेपं प्रदर्शितवान्। सूत्रितमेव इदानीं तु वृत्तिकारमतेन सूत्रेणैव आक्षेपः तत्र क्रियते इति। सूत्रितमेव इत्युक्ते सूचितमिति सूत्रारूढं तत्र सूत्रितं नाम सूत्रारूढं। द्वितीयकल्पे एव सूत्रारूढं भवति खलु, इदानीं सूत्रेण आक्षेपः इति सूत्रारूढं। पूर्वं तु तत्र उत्सूत्रं स्यात्, पूर्वम् उत्सूत्रम्, इदानीं तु सूत्रारूढं। तत्र सूत्राणि व्याचक्षाणः भाष्यकारः तत्र सूत्राणि व्याचक्षाणः भाष्यकारः सूत्रितमेव आक्षेपं दर्शितवान्, सूत्रारूढम् आक्षेपं दर्शितवान्। इदानीं तु सूत्रेणैव आक्षेपः क्रियते। तत्र अयम् आशयः, अयम् आक्षेपः सूत्रारूढः इदानीं भवति। इदानीं सूत्रारूढः क्रियते अनेन। पूर्वं तावत् व्याख्याने सूत्रे एव अस्ति इदं। पूर्वं तु सूत्रितमेव आक्षेपं दर्शितवान्। सूत्रारूढम् आक्षेपं पूर्वं भाष्यकारः व्याख्यानकाले प्रदर्शितवान्। सूत्रे अयम् आक्षेपः उक्तः इति प्रदर्शितवान्। इदानीं तावत् वृत्तिकारमतेन सूत्रेणैव आक्षेपः क्रियते। भाष्यकारः व्याख्यानेन आक्षेपः सूत्रगतः इति न वदति। एवं व्याख्यानं कृत्वा पश्यतु इदमेव सूत्रस्य अभिप्रेतम् इति न वदति। इदानीं सूत्रं साक्षादेव प्रश्नं करोति। इदानीम् आक्षेपपरतया सूत्रं व्याख्यातम्। एवं चोदनालक्षणोऽर्थो धर्मः इति सूत्रं पूर्वं। तदनन्तरं किं भवति, प्रश्नः कृतः, तत्र स्वर्गकामो यजयत इत्यादिकम् अस्ति, तत्सर्वं सत्यमपि भवितुमर्हति असत्यमपि भवितुमर्हति, लौकिकवाक्यानि तथैव भवन्ति किल, उभयथापि भवन्ति किल इति प्रश्नः कृतः। अयं प्रश्नः सूत्रितः जातः, सूत्रारूढः जातः, कारितः भाष्यकारेण पूर्वम्। इदानीं तु वृत्तिकारमतेन सूत्रमेव पूर्वपक्षः भवति, सूत्रमेव पूर्वपक्षः भवति इति पश्यतु। तत्र वृत्तिकारः किं करोति, न परीक्षितव्यम् इति वदति। वृत्तिकारः प्रत्यक्षं न परीक्षितव्यम्, अनुमानं न परीक्षितव्यम् इति वदति किल। तस्य निमित्तपरिष्टिः इत्यत्र निमित्तपरीक्षा न कर्तव्या इति सूत्रकारः वदति। अतः सूत्रेणैव आक्षेपः क्रियते इति उच्यते। तद् कथमिति उपादयति पश्यतु। तदिह चित्रादिवाक्यानि प्रमाणानि अप्रमाणानि वा इति विचार्यते। तदर्थं किं तेषां प्रमाणान्तरविरोधः अस्ति न वा इति विचारः क्रियते। प्रमाणान्तरविरोधः अस्ति चेत् अप्रमाणं, प्रमाणान्तरविरोधः नास्ति चेत् प्रमाणं। तत्र फलानाम् अनन्तरम् उपलब्धव्यानाम् अनुपलम्भात् अतत् साधनत्वं चित्रादीनाम् अवगम्यते। तत्र फलानाम् अनन्तरम् उपलब्धव्यानां फलानि अनन्तरम् उपलब्धव्यानि भवन्ति, फलानि अनन्तरम् उपलब्धव्यानि भवन्ति, परन्तु तानि नोपलभ्यन्ते। यागः क्रियते, उपलब्धव्यं फलं नोपलभ्यते। अतः अतत् साधनत्वं चित्रादीनाम् अवगम्यते, चित्रादीनाम् अतत् साधनत्वम् अवगम्यते। तदिदं प्रत्यक्ष अविसंवादे अवश्यं भाविनि सति तदभावाद् अप्रामाण्यम्। प्रत्यक्ष अविसंवादः प्रत्यक्ष विरोधः न स्यात्, अवश्यं भावी वर्तते प्रत्यक्ष विरोधाभावः। प्रत्यक्ष विरोधस्तु वर्तते, तदभावात् प्रत्यक्ष अविरोध अभावाद् अप्रामाण्यम्। क्वचित् तु प्रत्यक्ष विरोधाद् अप्रामाण्यम्। कुत्र? स एष यज्ञायुधि यजमानः अंजसा स्वर्गं लोकं याति। यज्ञायुधि इति शब्दस्य यज्ञायुध संयोग विशिष्ट शरीरम् उच्यते।
शरीरे किल यज्ञायुध संयोगः भवितुमर्हति यजमान शब्दस्तु कर्तृवचनः किल एवञ्च यज्ञायुधि यजमानो नाम शरीरम् इत्यर्थः यजमान शब्दः आत्मवाची नास्ति आत्मनः यज्ञायुधत्वाभावात् आत्मनः यज्ञायुधवत्वं नास्ति आत्मा सर्वगतः तस्य क्रिया नास्ति कर्तृत्वमपि नास्ति यज्ञायुध संयोगोऽपि नास्ति यज्ञायुधि इत्यत्र संयोगः एव अभिप्रेतः यज्ञ संयोगाभिप्रायश्च अयं यज्ञायुधि इति शब्दः यज्ञायुध संयोगं तत्र दिष्टाग्निहोत्रम् इति भवति दिष्टाग्निहोत्रे आयुधानि सर्वाण्यपि तत्र स्थाप्यन्ते मृताग्निहोत्रं प्रेताग्निहोत्रम् इति उच्यते संयोगाभिप्रायश्च अयं यज्ञायुधि इति शब्दः पात्रचयनस्तुत्यर्थत्वात् पात्र चयनं क्रियते पात्राणि तत्र स्थाप्यन्ते पात्राणां यत् स्थापनं तत् स्तुत्यर्थं यज्ञायुधि इति शब्दः वर्तते न स्वस्वामी भाव संबंध अभिप्रायः सः स तु गतः तदनन्तरं स्वस्वामी भावः न भवति प्रागपि पात्रचयनात् तत्सम्भवात् स्वस्वामी भावाभिप्रायः अयं शब्दः न भवितुमर्हति कुतः इति चेत् पात्रचयनात् पूर्वमपि अयमेव स्वामी अस्य पात्राणि किल तत्र स्थाप्यन्ते पात्रचयनात् पूर्वमपि अयमेव स्वामी किल अतः शरीरस्य च प्रत्यक्षसिद्धं प्रत्यक्षविरुद्धं स्वर्गगमनम् एवञ्च यज्ञायुधि यजमानः नाम शरीरं स्वर्गं कुत्र गच्छति तत्र कश्चन राजा त्रिशङ्कु स्वर्गं गतवान् कश्चन राजा विश्वामित्रस्य सविधे गत्वा अनेन शरीरेणैव इक्ष्वाकुवंशे कश्चन राजा त्रिशङ्कुः तत्र कश्चन राजस्य अन्यद् नाम सः तावत् वसिष्ठस्य सविधे गतवान् अनेन शरीरेणैव मया स्वर्गं प्रति गन्तव्यम् इति पृष्टवान् वसिष्ठः उक्तवान् तथा नास्ति कथम् एवं गन्तुं न शक्यते वसिष्ठः गुरुः इक्ष्वाकूणां गुरुः तथा कर्तुं न शक्यते इत्युक्तवान् न मया तथा गन्तव्यम् इति तदानीं तस्य कोपः जातः वसिष्ठस्य त्वं राक्षसो भव इत्युक्तवान् तथा उक्तं वा अहं किं करोमि वसिष्ठस्य पुत्रान् खादितवान् इत्यादिकम् अस्ति ततः सः किं कृतवान् ततः पूर्वं वा नाहं कथां सम्यक् न स्मरामि सर्वं बाल्यकाले पठितं तदनन्तरं विश्वामित्रस्य सविधे गतवान् वसिष्ठः कर्तुं न शक्यते इत्युक्तवान् अहं करोमि इति विश्वामित्रः तं प्रेषयामि इत्युक्तवान् तत्र देवतानां क्लेशः जातः अयं तु पुनः न स्वीकरोमि इत्युक्तवान् त्रिशङ्कु स्वर्गः इत्युच्यते तत्र तु सामान्यतः विश्वामित्रः तावत् ऋषिषु विश्वामित्रः सप्तसु ऋषिषु विश्वामित्रः नास्ति वसिष्ठः अत्रिभृगुत्सवसिष्ठ गौतम काश्यप आङ्गिरसः तत्र तु विश्वामित्रः नास्ति परन्तु विश्वामित्रः विशिष्टः गायत्री द्रष्टा किल अन्यथा अस्माकं ब्राह्मण्यं कुत्र अस्ति ऋषिषु विश्वामित्रः उत्कृष्टः वेदान्तदेशिकाः वदन्ति संकल्पसूर्योदयः नाटकम् एते विश्वामित्रगोत्राः कवेः प्रशंसा कर्तव्या किल ते वदन्ति तत्र सर्वेषां द्विजन्मत्वं केन भवति सर्वेषां द्विजन्मत्वं तावत् गायत्र्या भवति सा गायत्री अस्य कवेः यत् गोत्रं तद्गोत्र इति वदन्ति तथा प्रशंसाकरणेपि किञ्चित् सामर्थ्यम् अपेक्षितं किल सा विश्वजननी यदनन्यगोत्रा अस्य कवेः यद् गोत्रं तद्गोत्रमेव तस्याः भवति इति वदति अतः वयं सर्वेपि विश्वामित्रस्य विषये अत्यन्तम् अधवर्णाः सावित्र्या ऋषिः विश्वामित्रः इति किल उच्यते अस्तु तत्र प्रत्यक्षविरुद्धं स्वर्गगमनं शरीरस्य प्रत्यक्षविरुद्धं भवति स्वर्गगमनं न च कालान्तरेपि सम्भवति इदानीं मास्तु कालान्तरे शरीरं गच्छति इति वक्तुं शक्यते वा चेत् याति इति वर्तमानापदेशः वर्तते याति या प्रापणे इति धातुः लडन्त शब्दः याति इति वर्तमानापदेशः भस्मीभूतस्य च कालान्तरेपि तद् असम्भवात् भस्मीभूतस्य देहस्य कालान्तरेपि गमनं न सम्भवति अवगतं वा भस्मीभूतस्य च कालान्तरेपि तद् असम्भवात्
न च शरीरव्यतिरिक्तः कश्चित् आत्मा अस्ति तस्मात् अप्रमाणम् शरीरव्यतिरिक्तः आत्मा नाम कश्चन नास्ति शरीरव्यतिरिक्तः आत्मा नास्ति तस्मात् अप्रमाणम् एवम् अपौरुषेयस्यापि अप्रामाण्ये अपौरुषेयस्यापि चित्रया यजेत पशुकामः इति वाक्यस्य अप्रामाण्ये स्वर्गकामचोदनायामपि नाश्वसितुं युक्तम् अपौरुषेयस्यापि अप्रामाण्ये स्वर्गकामचोदनायामपि आश्वासः न कर्तव्यः एवं किल तत्र ऐहिकफलविषये अप्रामाण्यबुद्धिः जायते चेत् एवमेव स्वर्गकामो यजेत इत्यादि वाक्यमपि भवितुम् अर्हति इति किल नास्तिकः वदति नास्तिकः किं वदति अस्तु स्वर्गः कश्चन अस्ति तदर्थम् एवम् अनुष्ठानं कर्तव्यम् इति भवान् वदति प्रथमतः ऐहिकफलवाक्यानि सन्ति किल तत्र प्रामाण्यं वदतु कार्यर्या वृष्टिकामः यजेत वृष्टिकामः कार्यर्या यजेत वृष्टिर्भवति वा न वा इति पृच्छति वृष्टिः न भवति चेत् एवमेव सर्वमपि वाक्यम् अप्रमाणं भवति समस्तवेदः अप्रमाणम् इति सः वक्ष्यति अत एव वेदस्य प्रामाण्यकथनविषये बहु जागरूकतया वक्तव्यम् अत एव मयापि बहुवारम् इदं कृतमस्ति वेदे तदस्ति इदमस्ति अन्यदस्ति इति सर्वे वदन्ति किल वेदे सर्वमस्ति इति वदन्ति महाभारते सर्वमस्ति वेदे सर्वमस्ति इति वदन्ति वेदे सर्वमस्ति इति प्रतिज्ञा लौकिकानां सविधे न कर्तव्या अस्ति इति प्रतिज्ञायते च समर्थनीयम् वेदे सर्वमस्ति नास्ति इति न परन्तु अस्माकं ज्ञानं नास्ति चेत् एवं न वक्तव्यं तेन किं जातं तत्र विज्ञानिनां सविधे गत्वा वेदे तदस्ति एतदस्ति इत्युक्तौ प्रदर्शयति वदन्ति न इत्युक्तौ इदं सर्वमपि एवमेव इति वदन्ति एवं जातम् अतः जागरूकतया वेदस्य विषये अस्माभिः कार्यं कर्तव्यम् एवं प्रत्यक्ष अनुपलब्धि विरोधेन च आक्षिप्ते प्रामाण्ये प्रत्यक्ष अनुपलब्धि विरोधेन योग्यानुपलब्धि पूर्वम् अस्माभिः उक्तं किल योग्यानुपलब्धिः बहुविधा प्रमाण पंचकाभावः इत्युक्तं किल प्रत्यक्षाभावः प्रत्यक्षेण उपलब्ध्यभावः प्रत्यक्ष अनुपलब्धिः अनन्तरं प्रत्यक्ष अनुपलब्धि विरोधेन प्रत्यक्ष विरोधेन च आक्षिप्ते प्रामाण्ये प्रत्यक्ष विरोधः अस्ति प्रत्यक्ष अनुपलब्धि विरोधः अस्ति तेन प्रामाण्यम् आक्षिप्तं तेन प्रामाण्यं तावत् आक्षिप्तम् अत्र आक्षिप्ते सति विरोध परिहारम् उपेक्ष्यैव कारणदोष निराकरणेन पूर्वोक्तमेव सुतः प्रामाण्यं स्वपक्ष साधनत्वेन सिद्धान्तवादी दर्शयति किं भवति एवं प्रत्यक्ष विरोधः वर्तते अनुपलब्धिरपि वर्तते अनुपलब्धि विरोधः अपि वर्तते तेन प्रामाण्यम् आक्षिप्तं वेदस्य प्रामाण्यम् आक्षिप्तं तत्र सिद्धान्तवादी किं करोति विरोधः परिहर्तव्यः किल प्रत्यक्ष विरोधः अस्ति अनुपलब्धि विरोधः वर्तते इति पृष्टे विरोधः नास्ति इति किल वक्तव्यम् एवम् अनुक्त्वा कारणदोषः नास्ति अतः वेदः प्रमाणम् वेदः स्वतः प्रमाणम् इति पूर्वम् उक्तवान् किल तदेव पुनः वदति यतः सा युक्तिः अत्यन्तं दृढा भवति कारणदोषः वेदे नास्ति तर्हि वेदः कथम् अप्रमाणं भवेत् इति वदति औत्पत्तिकस्तु शब्दस्यार्थेन सम्बन्धः स्वाभाविकः नित्यः तस्य ज्ञानम् उपदेश ज्ञायते अनेन इति व्युत्पत्त्या ज्ञापकः उपदेशः वेदः ज्ञानं भवति ज्ञापकः भवति तस्य नाम कस्य धर्मस्य पूर्वं हि प्रत्यक्षादीनां स्वतः प्रामाण्यस्य लोकसिद्धत्वात् तदन्तर्गतत्वात् च शास्त्रमपि प्रमाणम् इत्येतावदुक्तं प्रत्यक्षादिकं स्वतः प्रमाणं तस्य निमित्तपरिष्टिः इत्यत्र प्रत्यक्षादीनां स्वतः प्रामाण्यं वर्तते इदं तु लोकसिद्धम् औत्सर्गिकं प्रत्यक्षं तावत् अप्रमाणम् इति कथं भवता वक्तुं शक्यते औत्सर्गिकम् अप्रामाण्यं तावत् कदाचित् उच्यते लोके इदानीं वयं पश्यामः अन्यद् उदाहरणं मया उच्यते
लोके जनाः सर्वेपि प्रायः समीचीनाः एव, जनाः सर्वेपि समीचीनाः एव, एवं किल? कदाचित् असमीचीनः कश्चन लभ्यते, जनाः असमीचीनाः इति, जनाः सर्वेपि असमीचीनाः कदाचिदेव समीचीनाः इति उच्यते चेत् बौद्धवत् उच्यते चेत् किं भवति ज्ञायते? वयं धैर्येण बहिः गच्छामो वा, बहिः गच्छामः, अटामः, एवं सर्वं कुर्मः किल? प्रायः जनाः समीचीनाः एव इति। तद्वत् तद्वत् प्रामाण्यं स्वतः प्राप्तं, ज्ञानस्य व्यभिचारित्वे विश्वासः किं निबन्धनः, इदमेव। ज्ञानं व्यभिचारि स्यात् तर्हि विश्वासः कथं भवति? पिता वदति पुत्रसविधे सन्ध्यावन्दनं कुरु इति वदति इति मन्यताम्। सन्ध्यावन्दनं कुरु इति सः वदति चेत् इदं वाक्यम् अप्रमाणम् इति चित् पुत्रः चिन्तयति वा? तथा नास्ति। पठ इति वदति, इदं वाक्यं प्रमाणम्, इदं वाक्यं प्रमाणमित्येव प्रथमतः गृह्णाति, अनन्तरं तत्र चिन्तयति। पितुः वाक्यं सन्ध्यावन्दनं कुरु इति वाक्यम् अप्रमाणं, यतः सन्ध्यावन्दनस्य व्यर्थत्वात्, सन्ध्यावन्दनस्य व्यर्थत्वात् इत्यादिकं स्वबुद्ध्या कल्पयित्वा किमपि करोति, एवं किल? सन्ध्यावन्दनम् अनुतिष्ठन्ति किल सर्वे इदानीं? ते तावत् पितृवाक्येनैव अनुतिष्ठन्ति। सन्ध्यावन्दनं बहवः त्यजन्ति किल? कुतः त्यजन्ति? तेपि आरम्भकाले सन्ध्यावन्दनं कृतवन्तः एव, अनन्तरं तैः बहु आवापोद्वापौ कृतौ, सन्ध्यावन्दनं व्यर्थम् इति अनन्तरं तैः निर्णीतमस्ति। प्रथमतः तु सन्ध्यावन्दनं कृतमस्ति तैरपि, अतः प्रामाण्यं तु स्वतः प्राप्तं। मया तु सन्ध्यावन्दनं न कर्तव्यम् इति नोच्यते। ये केचित् तत् नास्तिकाः भवन्ति चेदपि तस्य कारणम् एवमेव भवति। तथैव अन्यदपि भवति। इदानीं कश्चित् अस्माकं सखा वदति, अपरमार्थं किञ्चित् वदति, अस्माभिः किम् उच्यते? अयं वदति समीचीनमेव भवति इति चिन्त्यते, अनन्तरम् अस्माभिः विचार्यते, इदम् असमीचीनम् इति निर्णीयते। अतः स्वतः ज्ञानस्य व्यभिचारित्वे विश्वासः किं निबन्धनः इति उक्तवान्। पूर्वं हि प्रत्यक्षादीनां स्वतः प्रामाण्यस्य लोकसिद्धत्वात् तदन्तर्गतत्वाच्च शास्त्रमपि प्रमाणम् इत्येतावत् उक्तं, न तु कारणदोष निराकरणं कृतं। कारणदोषः न निराकृतः, कारणदोषः न कृतः, न निराकृतः। शास्त्रे कारणदोषः नास्ति इति नोक्तम्। यह तु शब्दार्थसम्बन्धस्य औत्पत्तिकत्वात्, शब्दार्थसम्बन्धः औत्पत्तिकः इति कृत्वा तद्वारा पुरुषानुप्रवेशाभावात् पुरुषाश्रयत्वाच्च शब्ददोषस्य अदुष्टमेव शास्त्रम्, अतः प्रमाणम् इत्युक्तम्। अत्र तु शब्दार्थसम्बन्धः औत्पत्तिकः, शब्दार्थसम्बन्धः औत्पत्तिकः इति कृत्वा तद्वारा पुरुषानुप्रवेशाभावात्, पुरुषानुप्रवेशः नास्ति, शब्ददोषस्तु पुरुषाश्रयः, शब्दे स्वतः दोषः कोऽपि नास्ति, पुरुषनिबन्धनः दोषः इति अदुष्टमेव शास्त्रम्, शास्त्रम् अदुष्टमेव, अतः प्रमाणम् इति उक्तम् चित्राक्षेपवादे। इतः परं शब्दार्थयोः सम्बन्धाक्षेपः क्रियते। अस्तु, सम्बन्धनित्यतया अप्रामाण्यं निराकृत्य स्वतः प्रामाण्यं साधितं, परः पुनराह शब्दार्थयोः सम्बन्धः एव नास्ति इति। श्वः वदामः।